सर्वेषां हार्दं स्वागतं। सुप्रभातं। प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। हार्दं स्वागतम्। अद्य वयं यथा पूर्वं मया उक्तं प्रश्नपत्रस्य उत्तराणि पश्यामः इति। तत्र यदि भवतां डैशबोर्ड इत्यत्र द्वितीया कोर्स प्रति गच्छन्ति चेत् तत्र तदपि दर्शयामि एकक्षणम्। सर्वेपि द्रष्टुं शक्नुवन्ति खलु? तत्र द्वितीया SSSS द्वितीया एग्जाम कॉर्नर इति अस्ति। तत्र यदि गच्छन्ति तत्र अन्ते क्वेश्चन पेपर इति एकम् अस्ति। तत्र जनवरी मासे, गत जनवरी मासे या परीक्षा जाता तस्याः परीक्षायाः प्रश्नपत्रम् अत्र स्थापितं वर्तते। एकवारं यदा इदानीम् अस्याः कक्षायाः सन्दर्भे एव भवन्तः अवलोकयितुं शक्नुवन्ति, उत्तराणि अपि चिन्तयितुं शक्नुवन्ति। तेन अद्य कक्षायां उत्तरदाने अपि भवतां सहायं भवति। अस्तु, तर्हि आदौ सूचनाः काः इति पश्यामः। तत्र संस्कृतेनैव परीक्षा लेखनीया। तत्र लिपिः देवनागरी एव भवेत्। पुनश्च एतत्तु वयं सर्वे जानीमः यत् प्रश्नसङ्ख्या सम्यक् दातव्या इति। पुनश्च क्वचित् 8 प्रश्नाः दत्वा 6 प्रश्नान् उत्तरत इति प्रश्नः भवति। तत्र आदौ यत् 6 लिखन्ति तस्यैव मौल्यमापनं भविष्यति। एतद्विषये अपि अवधानं यच्छन्तु। तर्हि उत्तराणि वक्तुं सिद्धाः वा? हस्तम् उत्तोल्य गच्छन्तु। निकुञ्ज महोदय। श्रूयते वा? निकुञ्ज नमो नमः। न श्रूयते महोदय। नमो नमः। श्रूयते किम्? हरि ओम् महोदय, भवतः ध्वनिः न श्रूयते। श्रूयते वा? एकक्षणं तर्हि। श्रूयते भगिनी?
राम राम राम, श्रूयते वा? क्षणमेकं महोदय, मया किमपि न श्रूयमाणमस्ति, एकवारं पश्यामि किं जातमिति। अधुना श्रूयते वा महोदय? सम्भाषणम् अहं तो श्रोतुं शक्नोमि। आम्, भवतः मम ध्वनिः ध्वनिः अपि आयाति वा? आम्, अधुना शृणोमि। आम्, दर्शयतु कृपया। आम् आम्, उत्तराणि एव वदामि किं वा आम्, प्रश्नः एव? प्रश्नमपि पठतु। अस्तु। चंद्रिका कीदृशी वर्तते? चंद्रिका शीतकारी आह्लादकारी च वर्तते। गोः कति पादाः सन्ति? गोः चत्वारः पादाः सन्ति। दशरथस्य वंशः कः? दशरथस्य वंशः रघुवंशः। सविता कदा रक्तः भवति? सविता उदये आस्तमये च रक्तः भवति। सम्यक् महोदय, उत्तराणि पश्यामः। अत्र रघुवंशः इत्यपेक्षया सूर्यवंशः इति लिख्यते चेत् समीचीनम् इति भाति। अस्तु अस्तु। अपि च मया अत्र न लिखितं अस्तमये इति, तद् योजयिष्यामि। उत्तराणि एकवारं पश्यन्तु। प्रायः यत्र अभ्यासेषु, पाठस्य अभ्यासेषु यथा प्रश्नाः आसन् तद्वदेव अत्र सन्ति, परन्तु अस्माभिः सर्वदा किम् इत्थमेव प्रश्नाः आयान्ति इति न चिन्तनीयम्। अग्रे घनश्याम महोदय। राम राम महोदय। राम राम राम। केन सर्वे तुष्यन्ति? प्रियवाक्य प्रदानेन सर्वे तुष्यन्ति। कस्य पुत्र शक्तिः? वसिष्ठस्य पुत्र शक्तिः। उपमन्युः कस्य शिक्षः? उपमन्युः धौम्य शिक्षस्य शिक्षः। तुलस्याः अन्य नामानि कानि? तुलस्या अन्य नामानि कृष्णवल्लभा, विष्णुवल्लभा, सुरसुंदरी, इति नामानि। अस्तु, सम्यक् महोदय, धन्यवादः। धन्यवादः। उत्तराणि पश्यामः। सर्वेषामपि वक्तुम् अवकाशः अस्ति, हस्तम् उत्तोलयन्तु। अग्रे तत्र यथा अत्र आदौ अस्ति किं हेडिंग, शीर्षकं किमस्ति? षण्णाम् एकवाक्येन उत्तरं संस्कृतेन लिखत इति अस्ति। केवलं षण्णां लिखन्ति चेदपि चिन्ता नास्ति, परन्तु षण्णां प्रश्नानाम् उत्तरं लेखनीयमेव, अयं नियमः। अग्रे
जयश्री भगिनी राम राम। व्यासेन रचिता ग्रंथः महाभारता वेदव्यासः अस्तु उत्तरं दर्शयामि पठतु। व्यास इत्यर्थग्रन्थः व्यासेन महाभारतम् इत्यर्थग्रन्थः रचितः चतुराध्यायात्मक ब्रह्मसूत्र विरचितम् 18 पुराणानि 18 उपपुराणानि च रचितानि परमर्षिणा व्यासेन। धन्यवादः। धन्यवादः भगिनी। अत्र एकवारं शीर्षकम् अवलोकयन्तु। त्रयाणां वाक्यद्वयेन त्रयेण वा उत्तरं संस्कृतेन लिखत इति अस्ति। अट्लीस्ट् किं वाक्यत्रयं वा लेखनीयं भवति। यावत् जानन्ति तावत् वाक्यत्रयेण उत्तरं लेखनीयम्। एतदपि पूर्वं पठितम् अस्माभिः। अग्रे किं केपि हस्तं न उन्नयन्तः सन्ति? अधुना हस्तं। गायत्री भगिनी। वृक्षाः स्वयमातपे तिष्ठन्ति सर्वे अन्यस्य छायाम् इच्छन्ति कुर्वन्ति फलानपि पराताय ददाति। अस्तु सम्यक् भगिनी। यदि श्लोकं लिखित्वा तस्य अर्थं लिखन्ति तर्हि इतोपि समीचीनं भवति। उत्तरं दर्शयामि। श्लोकलेखनेन किं यः परीक्षकः भवति सः किं चिन्तयति, आम् अयं श्लोकादिकं सर्वं जानाति, स्वयम् अर्थं लेखितुमपि शक्नोति इति भवति। गायत्री भगिनी उत्तरं पठतु। वृक्षाः स्वयमातपे स्थित्वा अन्येषां छायां प्रयच्छन्ति। वृक्षेषु यानि पुष्पाणि फलानि वर्धन्ते तानि अपि स्वयं न उपयुञ्जन्ति परातायैव फलादीनि क्षम्यताम्। परातायेन फलादीनि यच्छन्ति। एवं सत्पुरुष इव व्यवहरन्ति वृक्षाः। एवं धन्यवादः भगिनी। एवं सुभाषितस्य सारः लिख्यते चेदपि सम्यक् एव। यदि श्लोकं लिखित्वा सुभाषितं लिखित्वा उत्तरं दीयते चेदपि इतोपि समीचीनम्। अग्रे प्रायः कृष्णस्य कथां जानन्ति सर्वेपि। हरिन् मेहता महोदय। आं भगिनि। श्रीकृष्णः मालाकाराय किमिति आशीर्वादम् अयच्छत्। तत्र एकेन वाक्येन एव उत्तरं लभ्यते, परन्तु वाक्यत्रयं योजनीयम्। श्रीकृष्णः मथुरां गत्वा मालाकारस्य हस्ते मालां स्वीकृतवान्। मालाकारः स्वीकृतवान्। तर्हि मालाकाराय आशीर्वादं दत्तवान्।
किम् इति your Vamshaj will keep growing, but I do not know how to convert in Sanskrit. अस्तु उत्तरं दर्शयामि। भगिनि, यदा श्रीकृष्णः मथुराम् अगच्छत् तदा सः कस्यचित् मालाकारस्य गृहे अतिष्ठत्। सः मालाकारः कंसस्य कृते या मालाः सिद्धाः आसन् ताः कृष्णाय समर्प्य कृष्णपूजाम् अकरोत्। तेन सन्तुष्टः श्रीकृष्णः मालाकारय तमं वंशजाः दीर्घायुः प्राप्नुयुः इति आशीर्वादम् अयच्छत्। अस्तु, धन्यवादः। यदि एतावत् बहु दीर्घं भवति इति चिन्तयन्ति तर्हि एवमपि लेखितुं शक्नुवन्ति। श्रीकृष्णः मथुरायां मालाकारस्य गृहे अतिष्ठत्। तत्र मालाकारेण दत्ताः मालाः स्वीकृत्य सन्तुष्टः अभवत्। अतः सः आशीर्वादम् अयच्छत्। किमिति? तव वंशजाः दीर्घायुः प्राप्नुयुः इति। एतावदपि लेखितुं शक्नुवन्ति। अग्रे तत्र सम्बन्धः कल्पनीयः। किमर्थं सः आशीर्वादं यच्छति इति। केवलं तस्य गृहे किं स्थितवान् इति कारणं तत्र न, सः कृष्णस्य पूजां कृतवान्। अतः कृष्णपूजायाः अपि उल्लेखः करणीयः। अग्रे संध्या भगिनी। हरि ओम भगिनी। हरि ओम। पंडितः पुत्रान् आहूय किम् अवदत्? वृद्धः पंडितः तस्य मरणकाले पुत्रान् आह्वयति। आहूय वदति, मम मरणकालं समीपः। अहं मम द्रव्यान् क्षेत्रे निक्षेपितवान्। कुत्र निक्षेपितवान् इति अहं विस्मृतवान्। तदर्थं भवान् सर्वे क्षेत्रे अन्वेषयतु इति उक्तवान्। अस्तु, सम्यक् उक्तं भगिनी। एकरम् उत्तरं दर्शयामि, पठतु भगिनी। वृद्धः पंडितः आलसान् पुत्रान् आहूय, मम मृत्युकालः सन्निहितः वर्तते। क्षेत्रे क्वचित् मम धनं निखातम् अस्ति। तत् च सुरक्षितं वर्तते। परं स्मृतिभ्रंशात् कुत्र धनं निखातम् इत्यहं न स्मरामि इति इत्यवदत्। सम्यक् भगिनी, धन्यवादः। धन्यवादः भगिनी। तत्र केवलं तावदेव वदति सः। गत्वा कर्षणादिकं कुर्वन्तु इति सः न वदति। अतः तस्य लेखनम् अस्माभिः न कर्तव्यम्। ते पुत्राः स्वयम् अवगतवन्तः खलु, क्षेत्रस्य कर्षणं क्रियते चेत् वयं धनं प्राप्नुमः इति ते स्वयम् अवगच्छन्ति। अतः केवलं सः यावद् वदति, स्मृतिभ्रंशात् किम् अहं कुत्र स्थापितवान् इति न जानेति, तावदेव अत्र लेखनीयं भवति। यदि सुभाषितानाम् इत्यादीनां कंठस्थीकरणं क्रियते तर्हि
उत्तरलेखने बहु सुलभं भवति। निखातं यत्र कुत्रापि द्रव्यं क्षेत्रे सुरक्षितं। पुनः किं का पङ्क्तिः अस्ति, स्मृतिभ्रंशात् सुनिश्चितम् इति एतावन्तः अंशाः मुख्याः भवन्ति। अग्रे अद्य किं हस्तमेव न उत्तोलयन्तः सन्ति? चिन्ता नास्ति, न जानन्ति चेत् अहम् उत्तराणि दर्शयामि। भवतामपि किं कियत् स्मरन्ति इति तावदेव, अन्यत् किमपि नास्ति। धैर्येण हस्तम् उत्तोलयन्तु। रजनी भगिनी। तुलसी दले कानि कानि सन्ति? तुलसी दले पुष्कराद्यानि नद्याः पुष्कराद्यानि तीर्थानि गंगा आदि नद्याः सन्ति। अन्ये के गुणाः सन्ति तुलसी दले? देवताः। अस्तु, उत्तरं दर्शयामि भगिनी, पठतु। पठतु भगिनी। तुलसी दले कानि कानि सन्ति? तुलस्याः मूले सर्वतीर्थानि, मध्यभागे सर्वाः देवताः, अग्रभागे च सर्वे वेदाः वर्तन्ते। अपि च पुष्कराद्यानि तीर्थानि, गंगाद्याः नद्यः, वसुदेवः तथा इतरे देवाः च तुलसी दले सन्ति। तथा च तुलस्याम् अनेके औषध गुणाः सन्ति, येन चर्म व्याधयः नश्यन्ति, रोग निरोधक शक्तिः वर्धते। अस्तु, धन्यवादः भगिनी। धन्यवादः। अत्र तत्र पाठस्य आदौ एकः श्लोकः अस्ति, अन्ते च एकः श्लोकः अस्ति। तदुभयमपि अत्र मया संगृहीतम्। पुनश्च मध्ये तत्र तुलस्याम् औषधगुणाः सन्ति इति पाठे उपस्थापितं, तस्यापि अत्र उल्लेखः कृतः। अतः कदाचित् यदि श्लोकः न स्मर्यते तर्हि तस्य अर्थं वा भवन्तः अवगच्छेयुः। तत्र आदिमं श्लोकं वदामि। यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवताः। यन्मूले इति अस्ति। यत् मूलम् इत्युक्ते तुलस्याः मूलं। तत्र तुलस्याः इति भवन्तः योजयन्ति चेत् तत्र एकं वाक्यं भवति। तुलस्याः मूले सर्वतीर्थानि, यन्मूले सर्वतीर्थानि, तुलस्याः मूले सर्वतीर्थानि, यन्मध्ये सर्वदेवताः, मध्यभागे सर्वदेवताः। सर्वदेवताः इति समस्तं पदं कर्तुमपि शक्नुवन्ति। यदग्रे सर्ववेदाश्च, अग्रभागे वेदाः इत्यपि लेखितुं शक्यते। यदग्रे सर्ववेदाश्च तुलसीत्वां नमाम्यहम् इति अस्ति। तां पङ्क्तिं त्यजामः। अनन्तरम् अन्तिमे पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः तुलसीत्वां नमाम्यहम् इति वा इति तत्र अस्ति। तत्र नमाम्यहम् इत्यादिकं त्यक्तव्यं। यत्र एतेषु स्थानेषु एते सन्ति इति भवति तादृशं तत्र उल्लेखनीयं भवति। वासुदेवादयो देवाः तिष्ठन्ति तुलसीदले, तत्रैव प्राप्तमस्ति। अग्रे
हा, केवलं तत्र श्लोकः एव न लेखनीयः। ओ भगिनी काचित् पृष्टवती, केन् वि रैट् ओन्ली श्लोक? केवलं श्लोकं लिखन्ति चेत् तत्र वाक्यत्रयम् इत्यादि न भवति, अतः किञ्चित् श्लोकस्य अर्थं लिखन्ति चेत् सम्यक् भवति। प्रणय मिश्रा महोदय। नमो नमः महोदय। नमो नमः। अहं स्मरणं कर्तुं न शक्नोमि। अस्तु, दर्शयामि। एकलव्यः अयं महान् गुरुभक्तः। एषः गुरोः द्रोणाचार्यस्य मूर्तिं निर्माय धनुर्विद्याम् अभ्यस्यति। एवं अध्ययन समये कदाचित् द्रोणाचार्यः स्वस्य मूर्तिम् अपश्यत्। तत् दृष्ट्वा आश्चर्यचकितः द्रोणः एकलव्यं पर्यच्छत्। धनुर्विद्यायाम् एकलव्यस्य परिणतिं दृष्ट्वा द्रोणाचार्यः गुरुदक्षिणारूपेण अंगुष्ठम् अपृच्छत्। अनुक्षणं सः अंगुष्ठं कर्तयित्वा दक्षिणाम् अददात्। सम्यक्, धन्यवादः महोदय। अयं भागः पूर्वमपि अस्माभिः पठितः, अतः अभ्यासाः, पाठे विद्यमानान् अभ्यासान् प्रत्येकं पाठस्य अभ्यासं स्वयं उत्तरं प्रश्नमेकं दृष्ट्वा उत्तरं स्वयं लेखितुम् अभ्यासं कुर्वन्ति चेत् परीक्षायां सुलभं भवति। तत्र विषयद्वयम् अधिकृत्य इति अस्ति। तत्र 5 अथवा 3 नामानि दद्युः। तत्र एकस्य 3 अङ्कानि भवन्ति, अतः एकं 6 तः 8 वाक्यानि वा भवेयुः एव। अग्रे शांता भगिनी। अनुक्षणम् इत्युक्ते ऑन द स्पॉट इति अर्थः। नमस्ते भगिनी। नमस्ते भगिनी। श्रीरामः श्री महाविष्णोः अवतारः, सूर्यवंशस्य राजा आसीत्, दशरथस्य पुत्र आसीत्, आदर्शपुरुषः। पाठे विद्यमान कानिचन अंशान्, केचन अंशान्। बाल्ये वसिष्ठमहर्षेण सह असुरसंहारं कृत्वा अनन्तरं मिथिलापुरीं गत्वा शिवजापस्य अस्तु, उत्तरं दर्शयामि। प्रायः वयं कथां जानीमः एव सर्वेपि, परन्तु कदाचित् क्लेशः भवति वाक्ये कथं योजनीयम्। वाक्ये कथयितुं क्लेशः अस्ति। श्रीरामः सूर्यवंशीयः, दशरथस्य पुत्रः, कौसल्या अस्य माता। अस्य 3 अनुजाः आसन्। ते भरतः, लक्ष्मणः, शत्रुघ्नः च। बाल्ये रामलक्ष्मणौ विश्वामित्रेण सह वनं गत्वा यागं संरक्ष्य तत्र श्रीरामः ताडकां सुबाहुं च अमारयत्। ततः सीतां परिणीय पितुराज्ञया वनम् अगच्छत्। सुग्रीवस्य मैत्रीं प्राप्य सीताम् अन्विष्य लङ्कायां रावणं हत्वा अयोध्यां प्रति निवर्तत। एवं रामः स्वयं
बहूनि कष्टानि अनुभूय दुष्टशिक्षणं शिष्टरक्षणं च अकरोत्। अस्तु, धन्यवादः भगिनी। धन्यवादः। अत्र यदा वयम् एवं पैराग्राफ् एवं उत्तरलेखनं भवति तदानीम् एकम् अवधानं स्यात् अस्मासु। किम् इत्युक्ते वयम् आदौ किं लङ्लकारम् उपयोगं कुर्मः वा अथवा लट्लकारम् उपयोगं कुर्मः वा इति ज्ञानं भवेत्। यदि आदौ इदानीम् अत्र आसन् इत्यत्र लङ्लकारः श्रूयते, अतः सर्वत्र परिच्छेदे सर्वत्रापि लङ्लकारः एव स्यात्। मध्ये किं लोट् वा लोट् कदाचित् भवितुम् अर्हति, परन्तु लट्लकारः यदा लङ्लकारस्य प्रयोगः क्रियते लट्लकारः मध्ये मा भवतु, एतद् अवलोकयन्तु। पाठे अपि अस्मिन् पाठे सर्वत्र लङ्लकारः एव प्रयुक्तः अस्ति, अतः किमर्थं पठनाभ्यासं कुर्वन्तु इति तत्र किं गृहकार्यम् इत्यत्र किमर्थं दीयते इति अधुना अवगच्छन्ति। अग्रे वयं रामायणस्य कथां जानीमः, परन्तु वाक्ये कथं योजनीयम् इति अभ्यासं कुर्मः। अस्यापि अभ्यासः कृतः अस्माभिः पूर्वं। प्रियदर्शिनी भगिनी। नमस्ते भगिनी। नमस्ते। अहम् उत्तरं न जानामि। अस्तु, दर्शयामि। कुचेलः कुचेलः श्रीकृष्णस्य परममित्रम्, अनयोः मैत्री जगत्प्रसिद्धा। सांतीपनि महर्षेः आश्रमे कृष्णबलरामयोः सहपाठी आसीत्। विवाहात् परं पत्न्याः आग्रहेण कृष्णं द्रष्टुम् अगच्छत्। पृथुकम् अपि अनयत्। कृष्णं दृष्ट्वा सन्तोषमनुभवत् कुचेलः। कृष्णः स्वस्मै आनीतं पृथुकं खादित्वा सन्तुष्टो भवत्। गृहं वेलायां परिवर्तनादिकं दृष्ट्वा भ्रान्तः कुचेलः सर्वज्ञस्य श्रीकृष्णस्य महिमानम् अजानात्। अस्य सुदामा, श्रीदामा इत्यापि नामान्तरमस्ति। अस्तु, सम्यक् भगिनी, धन्यवादः। हरीन् मेहता महोदय, प्रश्नस्य उत्तरं प्राप्तम् इति चिन्तयामि। कुचेलः, श्रीदामा, सुदामा इति एकस्यैव व्यक्तेः नामानि। अग्रे रेणुका भगिनी। राम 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 रे। राम राम राम। उद्योगिनं पुरुषसिंह उपैति लक्ष्मीं, दैवेन देयमति का पुरुषा वदन्ति। दैवं निहत्य पुरुपौरुषमात्मशक्त्यात्, यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। सम्यक्। अर्थं वक्तुं शक्नोति वा भगिनी? अस्तु, चिन्ता नास्ति। तत्र आङ्ग्लेन अर्थः महोदयेन दत्तः अस्ति। यदि एकेपि संस्कृतेन एव अर्थं लेखितुम् इच्छन्ति तेषाम् इदम् उपयोगाय भवति।
रेणुका भगिनी पठतु। उद्योगिनं पुरुषसिंह उपायते लक्ष्मीः दैवेन देयमति का पुरुषा वदन्ति दैवं निहत्य कुरु पौरुषमात्मशक्त्या यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। अतः ये उद्यमशीलाः तान् लक्ष्मीः स्वयम् आश्रयति ये दैवेन एव अनुग्रहीत्यमिति निरीक्षन्ते ते का पुरुषाः दैवम् अनवलम्ब्य स्वयं परिश्रमः करणीयः। परिश्रमे कृते सत्यपि फलं यदि न लभ्यते तर्हि दोषः कः? अस्तु, सम्यक् भगिनी, धन्यवादः। धन्यवादः। राम राम। तत्र पूर्वं गतपर्याये महोदयेन अपि अस्य किञ्चित् कथं यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः इति प्रश्नः भवति चेत् यत्ने एव दोषः इति उत्तरं तथा अस्माभिः चिन्तनीयम् इति उक्तं महोदयेन। आङ्ग्लभाषया तु महोदयेन उत्तरं दत्तमस्ति तत्र पूर्वासु कक्षासु, तत्र अवलोकयन्तु। अग्रे प्रकाश मोहिनी भगिनी। नमस्ते भगिनी। नमस्ते। कर्ता कार्यता चैव प्रेरकश्च अनुमोदकः सुकृते दुष्कृते चैव चत्वारः संभागिनः। अर्थः ज्ञायते वा भगिनी? In Sanskrit or English? English आमाम्, आङ्ग्लेन वदतु, चिन्ता नास्ति। The doer and the person who is making the person do it, the motivationer and the one who supports that work, all four are get the result whether it is good work or bad work. अस्तु, सम्यक्। अहं संस्कृतेन अर्थं दर्शयामि, तदपि पठतु भगिनी। कर्ता कार्यता चैव प्रेरकश्च अनुमोदकः सुकृते दुष्कृते चैव चत्वारः संभागिनः। अर्थात कर्ता यह कार्यं करोति, कार्यता यह कार्यं कारयति, प्रेरकः यह कार्य करणे प्रेरयति, अनुमोदकः यह कार्य करणे अनुमोदते। एते चत्वारः अपि सुकृत दुष्कृत कार्यफलेषु संभागिनः भवन्ति। अस्तु, धन्यवादः भगिनी। धन्यवादः। अत्र कर्ता कारयिता इत्यस्य पुनः विवरणं नापेक्षते इति मन्ये। अत्र अवलोकयन्तु, चत्वारः अङ्काः सन्ति एकस्य प्रश्नस्य कृते। अतः श्लोकः कण्ठस्थीकरणीयः। यदि कण्ठस्थीकरणं क्रियते तर्हि एव दोषेण विना श्लोकं वा सुभाषितं वा लेखितुं शक्नुमः। यदि तत्र भवन्तः सम्यक् लिखन्ति तर्हि चतुर्षु अङ्कद्वयं वा प्राप्स्यन्ति। अग्रे
अत्र सन्दर्भे एकक्षणं राजमातङ्गी भगिनी। सन्दर्भलेखनसन्दर्भे सामान्यतया किं भवति, कः पाठः उल्लेखः करणीयः, कः पाठः, कं वदति, कः वदति, सन्दर्भः कः, कस्मिन् सन्दर्भे वदति, इत्युक्ते कदा वदति इति एते अंशाः स्युः। यद्यपि तत्र प्रश्नेषु सन्दर्भः न प्रश्नरूपेण न पृष्टः, परन्तु वयं तस्य उल्लेखं कुर्मः चेत् समीचीनम्। अतः तत्र पूर्वमपि मया प्रदर्शितं, यदा सन्दर्भस्य प्रश्नः आसीत् तथा लेखितुमपि शक्नुवन्ति। राजमातङ्गी भगिनी पठतु। आं महोदय, राम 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 महोदय। राम राम। गवां क्षीरं मा स्वीकुरु, कः पाठः, यः उपमन्यु गुरुभक्तः उपमन्यु इति पाठात् स्वीकृतं। कः यदा उपमन्युः क्षीरं पीत्वा इति वदति, तर्हि गुरुं इति उपदेश दत्तवान्। कः वदति, गुरुः उपमन्युं वदति, कं प्रति वदति, उपमन्युं प्रति वदति। उत्तराणि दर्शयामि। तत्र केवलं अस्तु, प्रथम आदौ पठतु भगिनि, अनन्तरं वदामि। इदं वाक्यं गुरुभक्तः उपमन्युः इति पाठात् स्वीकृतं। यदा उपमन्युः गवां पयसा वृत्तिं कल्पयामीति वदति, तदा धौम्यः एतत् वाक्यं वदति। कः वदति, इदं वाक्यं गुरुः धौम्यः वदति। कं प्रति वदति, इदं वाक्यं धौम्यः उपमन्युं प्रति वदति। अस्तु, धन्यवादः। धन्यवादः। अत्र किं भवति, केवलं कः वदति इत्यत्र गुरुः इति यद्यपि वयं जानीमः, केवलं गुरुः इति उत्तरलेखनेन द्वितीयायां बहुषु पाठेषु गुरुशब्दः अस्माभिः दृष्टः। तर्हि कः गुरुः इति अस्माकं तत्र संशयः स्यात्। अतः गुरुः धौम्यः अथवा केवलं धौम्यः इदं वाक्यं वदति इत्यपि शुद्धमेव। अतः व्यक्तीनां नामानि यत्र भवन्ति तत्र तेषां नामानि सम्यक् लेखनीयं, कः सः व्यक्तिः इति निर्देष्टव्यम्। अग्रे यदा पाठं वयं पठन्तः आस्म तदानीं अयं क्लेशः नानुभूतः इति मन्ये। जयलक्ष्मी भगिनी अग्रे। यतोहि एकस्मिन् पाठे एव प्रश्नत्रयं चत्वारः प्रश्नः सन्दर्भानुसारम् आसन्। तत्र किमर्थं पाठः अस्मात् पाठात् स्वीकृतम् इति, किमर्थं लेखनीयम् इति केषाञ्चित् प्रश्नः उदितः स्यात्, परन्तु अन्तिमायां परीक्षायां तस्य उपयोगः भविष्यति। नमस्ते भगिनी, राम राम। नमस्ते, राम राम राम। हस्य पुस्तकं नास्ति, अहं न जानामि हाउ टू गेट द बुक। कृपया सहायं कुरु। भगिनी, भवती सुरसरस्वती तत्र एकवारमपि कांटेक्ट न कृतवती वा, सम्पर्कं न साधितवती वा? कांटेक्ट नंबर दत्तवती वा? न, तत्र अस्माकं वेबसाइट मध्ये अपि तेषां दूरवाणी संख्या अस्ति, मेल आईडी अस्ति। अहं ट्राई करोमि, बट नो यूज। अद्य पुनः एकवारं सम्पर्कं करोतु भगिनी, यतोहि एवमेव वदतु अथवा सन्देशं मेल प्रेषयतु, परीक्षाः सन्निहिताः, एतावता पुस्तकं न प्राप्तवती इति एवं सन्देशं प्रेषयतु। टू विच ईमेल आईडी? तत्र कोर्स पेज मध्ये अस्ति, आम् आम्, एकवारम् अवलोकयतु। आम्।
उत्तरं पठतु भगिनि। प्रश्नं अहं न जानाति? जान- अस्तु, दर्शयामि। आम् आम् आम्। अप्रियमपि सत्यं वदति तव विमाता। कः पाठः? इदं वाक्यं बालको ध्रुवः इति पाठात् स्वीकृतं। यदा ध्रुवः वृत्तान्तं स्वमातरं सुनीतिं वदति तदा सा एतत् वाक्यं वदति। का अवदत्? ध्रुवस्य माता सुनीतिः अवदत्। विमाता का? विमाता सुरुचिः। अस्तु, धन्यवादः भगिनि। राम राम। अत्र प्रश्ने का अवदत् इति अस्ति, कं प्रति अवदत् इति यद्यपि नास्ति, परन्तु अत्र यदि अस्माभिः पूर्वमेव निर्दिश्यते अथवा सन्दर्भं निर्दिश्य यथा प्रश्नाः सन्ति, का अवदत्, विमाता का, कः पाठः इति एतावतां प्रश्नानामपि उत्तरं दीयते चेदपि सम्यक् एव, परन्तु सन्दर्भः लेखनीयः एव। अग्रे वैष्णवी भगिनी। नमो नमः महोदय। नमो नमः। एषा वृत्तिः नोचिता। उत्तरं दर्शयामि। आम् आम् महोदय। कः पाठः? इदं वाक्यं गुरुभक्तः उपमन्युः इति पाठात् स्वीकृतम्। यदा गुरुः धौम्यः उपमन्युं केन वृत्तिं कल्पयसि इति पृच्छति तदा प्रथमां भिक्षां गुरवे समर्प्य अपरां भिक्षां चरामि इति वदति। एतत् श्रुत्वा गुरुः एवं कथयति। कः वदति? इदं वाक्यं गुरुः धौम्यः वदति। कं प्रति वदति? इदं वाक्यं धौम्यः शिष्यम् उपमन्युं प्रति वदति। अस्तु, सम्यक् भगिनी, धन्यवादः। धन्यवादः। यथा पूर्वमुक्तं गुरुः शिष्यः इत्यादि स्थानेषु कः सः व्यक्तिः, धौम्यः वा उपमन्युः वा अथवा कदाचित् तत्र मन्त्री पुनः महाराजस्य किञ्चित् पाठः अस्ति, तत्रापि गुरुः इत्यादि अस्ति। अतः सम्यक् अवलोक्य उत्तरं लिखन्तु। अग्रे लोकोक्तीनाम् अभ्यासः करणीयः इति मया पूर्वम् उक्तम्। अर्थम् अपि अभ्यासं कृतवन्तः इति चिन्तयामि। घनश्याम महोदय। राम राम महोदय। राम राम राम। सत्संगः स्वर्गवासः। Being in the company of noble people is akin to being a celestial resident. Na pushparthi sinchati shushka urksham. Man desiring flower does not water withered tree. Nasti dhanya samo yartaha. No wealth equals grain. धन्यवादः महोदय। धन्यवादः। एवं सर्वासां लोकोक्तीनामपि लोकोक्तिः का, तस्य अर्थः कः इत्यपि ज्ञातव्यम्। अत्र कस्य महोदयः प्रश्नः पृष्टवान्, बालको ध्रुवः इति लेखनीयं वा बालकः ध्रुवः इति लेखनीयं वा इति। तत्र अस्मात् पाठात् स्वीकृतम् इति यत्र प्रश्नः भवति, बालको ध्रुवः इत्येव पाठस्य नाम अस्ति इति कारणतः बालको ध्रुवः इति पाठात् इत्येव समीचीनम्।
अग्रे प्रवीण महोदय। चतुर्थं पदं लिखत। मुनिः मुनिना, वाल्मीकिः वाल्मीकिना, पिता पितरः, भ्राता भ्रातरः, पठ पठित्वा, लिख लिखित्वा, वासुदेवः वसुदेवः, व्यासः शुकः, वासुदेवः पुत्रः, वसुदेवः पिता, व्यासः पुत्रः, व्यासस्य पिता व्यासस्य पिता वसिष्ठः, वसिष्ठस्य नप्ता व्यासः। क्षम्यताम्, आत्मजं वन्दे इति अस्ति श्लोके। वासुदेवः वसुदेवः, व्यासः पराशरः। सम्यक् सम्यक्, धन्यवादः महोदय। धन्यवादः। अत्र संदर्भं कथं तत्र रिलेशन् सम्बन्धः कथं कल्पितः इति अस्माभिः अवगन्तव्यम्। मुनिः इति एकवचनं प्रथमा विभक्तिः, मुनिना तृतीया विभक्तिः एकवचनम्, अतः उत्तरमपि तृतीया विभक्तौ एव भवेत्। पिता एकवचनं, पितरः, पिता पितरौ पितरः प्रथमा विभक्तिः बहुवचनं, बहुवचने अस्ति भ्राता भ्रातरौ भ्रातरः इति बहुवचने। पठ धातुः दत्तः, पठित्वा इति त्वान्तम् अस्ति, अतः लिखित्वा इति भवति। यदि पठितुम् इति तुमुन्नन्तं दीयते तर्हि लेखितुम् इति उत्तरम्। वासुदेवः इति कृष्णस्य नाम, वसुदेवस्य पुत्रः वासुदेवः, अतः अत्र पुत्रः पिता इति एवं क्रमः अस्ति। अतः व्यासः पुत्रः, व्यासस्य पिता पराशरः। यदि वसुदेवः अनन्तरं वासुदेवः इति यदि अभविष्यत् तर्हि शुकः व्यासः इति उत्तरं भविष्यति। अतः श्लोके आदौ एव अस्ति व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम् इति। अग्रे प्रियदर्शिनी भगिनी। सुधा सुदः बालकाय बालिकायै भीतः धीरः। भीतः इत्युक्ते यः भयं प्राप्तवान्। अन्यलिङ्गे परिवर्तयेत। आम्, भीता। सम्यक् सम्यक्, धन्यवादः भगिनी। विशेषणम् अद्य भीतः इति विशेषणं। भीतिः मास्तु, भीता। हा, भीतः इति विशेषणमेव। धन्यवादः। अत्र सर्वदा केवलं प्रश्नपठनात् पूर्वं प्रश्नस्य शीर्षकम् अस्माभिः अवश्यं पठनीयम्। अन्ये लिङ्गे अस्ति वा, चतुर्थपदम् इति अस्ति वा, अथवा समानार्थकम् इति अस्ति वा इति प्रथमं शीर्षकं पठित्वा उत्तरं दद्मः। भगिन्या उत्तरं सम्यक् एव उक्तं। सुतः सुता सुतः, बालकाय चतुर्थी विभक्तिः पुल्लिङ्गः, बालिकाय इति स्त्रीलिङ्गे, भीतः भीता। अग्रे हरीन् मेहता महोदय। आं भगिनि।
रिक्तस्थानानि कोष्ठकदत्तशब्दस्य उचितैः विभक्तिरूपैः पूरयतः। रविं परितः भूमिः भ्रमति, त्वं मया सह आगच्छ, कावेर्यै नमः। सम्यक्, धन्यवादः। धन्यवादः। हाँ, जानन्तु इति कश्चन विभागः अस्माभिः पठितः। तत्र एते अंशाः सन्ति। यदा परितः उभयतः इत्यादि अव्ययं भवति तदानीं द्वितीया विभक्तिः, यदा सह साकं सार्धं समम् इति अव्ययं भवति तदा तृतीया विभक्तिः, यदा नमः इति योगे चतुर्थी विभक्तिः इत्यादि अस्माभिः पठितम्। अतः तादृश अंशान् अपि अवगच्छन्तु। अग्रे अद्वैत महोदय। रामः आम्रफलं स्पृहयति। स्पृहयति इति योगे का विभक्तिः भवति? चतुर्थी विभक्तिः भवति। आम्रफलायाः। आम्रफलायाः। फलाय। फलाय। तर्हि वाक्यं वदतु पुनः। रामः आम्रफलाय स्पृहयति। सम्यक्। डैश अन्तः हृदयम् अस्ति। देहस्य अन्तः हृदयम् अस्ति। सम्यक्, धन्यवादः। धन्यवादः। अन्तः योगे षष्ठी विभक्तिः, बहिः योगे पंचमी विभक्तिः। अत्र कदाचित् भ्रमः स्यात्। षष्ठी विभक्तौ पुरतः, पृष्ठतः, वामतः, दक्षिणतः इत्यादीनां योगे अपि षष्ठी विभक्तिः भवति। अग्रे कृष्णमूर्ति महोदय। लब् धातुः लट् लकारः प्रथमपुरुष एकवचनम्। नमत लोट् लकारः लोट् लकारः। नम् धातुः लोट् लकारः प्रथमपुरुषः एकवचनम्। अवदत् लङ् लकारः बद् धातुः मध्यमपुरुषः एकवचनम्। निवसामः लट् लकारः उत्तमपुरुषः लट् लकारः उत्तमपुरुषः बहुवचनम्। अपाहरत् लङ् लकारः मध्यमपुरुषः एकवचनम्। अस्तु, उत्तराणि दर्शयामि महोदय, पठतु तानि एकवारम्। दुर्लभप्राप्तौ लट् लकारः प्रथमपुरुषः एकवचनम्। नमत नम् प्रह्वत्वे शब्दे लोट् लकारः मध्यमपुरुषः बहुवचनम्। अवदत् बद् त्यक्तानं वाचि लङ् लकारः प्रथमपुरुषः एकवचनम्। निवसामः नि प्लस् वंश निवासः लट् लकारः उत्तमपुरुषः बहुवचनम्। अपाहरत् हप् हट् हरणे लङ् लकारः प्रथमपुरुषः एकवचनम्।
अस्तु, धन्यवादः। धन्यवादः। अत्र अस्माभिः लट् लकारः तु सर्वैः ज्ञायते एव, परस्मैपदी पुनः आत्मनेपदौ च। अवदत् इति लङ् लकारः, यदि एकं रूपं वयं जानीमः, उदाहरणार्थं पट् धातोः लट् लकारः, लङ् लकारः, लोट् लकारः, लृट् लकारः, तस्य रूपाणां यदि कण्ठस्थीकरणं सम्यक् अस्ति, विना दोषम् अस्ति, तर्हि अन्येषां धातूनां, परस्मैपद धातूनां रूपाणि शीघ्रं सुलभतया ज्ञातुं शक्नुमः। अतः कस्यचित् धातोः एकस्य धातोः वा यदि अभ्यासं कुर्मः तर्हि उपयोगाय भवति। यदि सर्वेषां धातूनां तथा अप्लै कुर्वन्ति, एवं लङ् लकारः चेत् एवं भवति, लट् लकारः अवदन् इति अस्ति चेत्, इदानीं पठ् धातुम् अहं जानामि, अवदन् इति वद् धातोः रूपाणि न जानामि, तर्हि अपठत्, अपठताम्, अपठन्, अपठन् इति प्रथमपुरुषः बहुवचनं। तर्हि अत्र अवदन् इति प्रश्नः अस्ति, तर्हि एतदपि प्रथमपुरुषः बहुवचनमेव भवति इति अस्माभिः ऊहनीयम्। अतः एकस्य धातोः वा इतरलकारेषु रूपाणाम् अभ्यासः सम्यक् स्यात्। अस्तु, अग्रे तत्र पूर्वं किं केवलं 10 संवत्सराणां नामानि लिखत इति प्रश्नः भवति स्म, परन्तु कदाचित् एवं श्लोकं पूरयत इत्यपि गतपर्याये तु दत्तवन्तः। अतः श्लोकस्य यदि अभ्यासं कुर्मः तर्हि इतोपि सम्यक् एव। अत्र पूर्वस्मिन् एकः प्रश्नः अस्ति, दर्शयामि। अत्र एतेषां धातु लकार पुरुष वचनानि च लिखत इत्येव प्रश्नः अस्ति। अतः क्रमः यदि सः एव अस्ति तर्हि सम्यक्। इदानीं लभते इति अस्ति, लभ् लट् प्रथम एकवचनम् इति लेखने तथा स्वारस्यं न भवति। तत्र लभ् धातोः अथवा लभ् धातुः लट् लकारः प्रथमपुरुषः एकवचनम् एवं वा लिखन्तु, अथवा लभ् धातोः लट् प्रथमपुरुष एकवचनं, तत्र धातुः इति लेखनीयं भवति। अमिता भगिनी। राम राम भगिनी। राम राम राम। बहुधान्य प्रमाति च विक्रमो वृषवत्सरः चित्रभानुश्च स्वभानुश्च तारणः पार्थिवो व्ययः सर्वजित् सर्वधारी च विरोधी विकृति खरः नन्दनो विजयश्चैव विजयश्च एव जयो दुर्मुखौ जयो मन्मथ दुर्मुखौ जयो मन्मथ दुर्मुखौ। सम्यक्, धन्यवादः भगिनी, अभ्यासः सम्यक् कृतः। अग्रे केवलं भवन्तः श्लोकानाम् अभ्यासं कुर्वन्ति चेतेव अङ्कद्वयम् अङ्कचतुष्टयं भवन्तः प्राप्नुवन्ति।
अस् धातोः रूपाणि लिखत इति प्रश्नः अस्ति। ज्योतिलक्ष्मी भगिनी। नमस्ते भगिनी। नमस्ते। अस् धातोः लट् लकार रूपाणि अस्ति स्तः सन्ति असि स्थः स्थ अस्मि स्वः स्मः। सम्यक्। उत्तराणि पश्यामः। क्षम्यताम्, अत्र लट् लकारः इति भवेत्। दा धातोः अपि वक्तव्यम्। एकक्षणं। उत्तराणि अनन्तरं भवन्तः यद्यपि स्मरन्ति तथापि दर्शितवती। एवं यदि कोष्टकं निर्माय लिखन्ति चेत् भवताम् उत्तरपत्रं सुन्दरं दृश्यते। अग्रे दा धातोः दा धातोः लट् लकार रूपाणि ददाति दत्तः ददति ददासि दत्थः दत्थ ददामि दद्वः दद्मः। सम्यक्। धन्यवादः। धन्यवादः भगिनी। सर्वं लेख। एकक्षणं। किं भगिनी? सर्वं लेखनीयं वा? दुदाङ् दाने जुहोत्यादिः उभयपदी सकर्मकः एवं। यदि इत्यादि जुहोत्यादि इत्यादिकं न लिखन्ति चेदपि दुदाई दाने कर्तरि वर्तमाने लट् लकार परस्मैपद रूपाणि इति एतावत् लिख्यते चेदपि अलम्। अस्तु भगिनि, धन्यवादः। अस्तु, धन्यवादः। यदि वर्तमानकाले इत्यस्य लेखनस्य अपेक्षा अपि नास्ति, यतोहि लट् लकारः सर्वदा वर्तमानकाले एव भवति, अतः दुदाई दाने कर्तरि लट् लकार परस्मैपद रूपाणि इत्यपि लेखनेन अलम्। धन्यवादः। धन्यवादः। अत्र दा धातौ ददति इति बहुवचनं ददन्ति इति न भवति। तत्र दा धातौ यच्छ इति आदेशः भवति। यदा यच्छ इति आदेशः भवति तदानीं यच्छति यच्छतः यच्छन्ति इति रूपं भवति। अत्र वयं दा धातोः केवलं ददाति इति रूपं पठितवन्तः, अतः यच्छति इति प्रश्नः प्रायः न भवेत्। यदि भवति तर्हि दुदाई दाने इति लिखित्वा आवरणे यच्छ इति लिखित्वा अनन्तरं यच्छति यच्छतः यच्छन्ति इति रूपाणि लेखितुं शक्यानि। यच्छति इति क्रियापदस्यापि दा धातुः एव, अतः। अस्तु, राधाकृष्णन् महोदय। कस्य सेवेन सर्वव्याधयः नश्यन्ति? काभ्यां जनानां व्यवहारं पश्यन्ति? पुनः प्रश्नं सम्यक् पठतु महोदय। ओके। तुलसी कषायस्य सर्वेण सर्वव्याधयः नश्यन्ति। कस्य सेवनेन सर्वव्याधयः नश्यन्ति? चर्मव्याधयः नश्यन्ति। परमेश्वरः नेत्राभ्यां जनानां व्यवहारं पश्यति। परमेश्वरः काभ्यां जनानां व्यवहारं पश्यति? व्यासमुनिः श्रीमन्नारायणस्य अंशेन अवतरत्। व्यासमुनिः कस्य अंशेन अवतरत्? सम्यक् सम्यक् महोदय, उत्तराणि दर्शयामि। अत्र तुलसी कषायस्य इति एकवचनमस्ति, अतः कस्य
नेत्राभ्याम् इति द्विवचनं निर्दिष्टम्, अतः काभ्यां। श्रीमन्नारायणस्य एकवचनं कस्य अंशेन इति। अस्तु, अग्रिमप्रश्नः। धन्यवादः महोदय। अन्नपूर्णा भगिनी। राम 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 भगिनी। राम राम राम। भरतस्य माता कैकेयी। कस्य माता कैकेयी? विमातु वचनेन मनः कलुषितम्। विमातु कस्य वचनेन मनः कलुषितम्? माता इति स्त्रीलिङ्गशब्दः। काः वचनेन मनः कस्य इत्यस्यैव आकारं करोतु। कस्याः वचनेन? कस्याः वचनेन मनः कलुषितम्? आदिशक्तेः त्रीणि रूपाणि सन्ति। शक्तिः इति स्त्रीलिङ्गः। समानं विमातुः इत्यत्र कथं प्रश्नः कृतः तथैव। कस्याः त्रीणि रूपाणि सन्ति। सम्यक्, धन्यवादः भगिनी। धन्यवादः। यदा एवं प्रश्नाः भवन्ति, कः लिङ्गः इति अस्माभिः ज्ञातव्यः। इदानीं विमातुः, विमाता इति शब्दः, मातृशब्दः यथा भवति तथैव विमाता। तर्हि मातुः इति पंचमी पुनः षष्ठी विभक्तौ भवति। उभयत्रापि समान किं शब्दः समानः एव। कस्याः काभ्यां काभ्यः कस्याः कयोः कासाम् इति। अत्र कस्याः इति प्रश्नः भवति। पुनः आदिशक्तेः, आदिशक्तिः इति स्त्रीलिङ्गशब्दः। शक्तिः, सिद्धिः, बुद्धिः, मतिः इत्यादयः इकारान्त स्त्रीलिङ्गशब्दाः। अतः अत्रापि कस्याः इत्येव प्रश्नः भवति। अग्रे भुवनेश्वरी भगिनी। सः पाकं न जानामि। पुनः अस्तु, उत्तरं दर्शयामि, पठतु भगिनी। असकृत्। अग्रिमं वदति वा? वामः दक्षिणः। सम्यक्। दूरं समीपं। हाँ, साधुः। अस्तु, उत्तरं दर्शयामि। अस्तु, धन्यवादः भगिनी।
साधुः सम्यक् अपि एकः अर्थः न किं गुड् गुड् इत्यपि अर्थः अस्ति तदानीम् असाधुः इति भवति परन्तु प्रायः कस्मिन् पाठे आगतः इति स्मरणीयं यतोहि तत्र साधुः इति किम् अयं साधुजनः इति यथा उच्यते तेन रूपेण अर्थः दत्तः इति कृत्वा अतः दुष्टः इति दत्तम्। अस्तु अग्रे धन्यवादः। अग्रे हरिन् महोदय। आं भगिनि। अधः प्रदत्तपदानां सन्धि विभज्य सन्धिनां लिखत। चार्थे च प्लस अर्थे सवर्ण दीर्घ संधि अथैकस्मिन् अथ प्लस एकस्मिन् वृद्धि संधि। नारदोपदेशेन नारद प्लस उपदेशेन गुण संधि। न्यवेदयत् नि प्लस अवेद सॉरी वन सेकंड न्यवेदयत् नि प्लस अवेदयत् इज इट ओके नि प्लस अवेदयत् यान्तवान्त संधि यान्तवान्तः वा नि प्लस अवेद नि इति इकारः अस्ति इकारस्य स्थाने यु इति आदेशः चेत् ओके यणसन्धि सम्यक्। कोत्र क प्लस को प्लस अत्र पूर्वरूप संधि। मूढास्ते मूढ प्लस अस्ते सवर्ण दीर्घ संधि। अत्र विसर्ग संधिः भवति। ओ मूढः ओके तत्र पूर्वं मूढास्तु इति आसीत् प्रश्नः अतः तत्र मया सवर्ण दीर्घ संधिः प्रदर्शितः अत्र मूढास्ते इति अस्ति विसर्ग संधिः। एतस्य विसर्ग संधेः यत्र एवं स इति आदेशः भवति तत्र विसर्ग संधिः भवति। समीचीनम् ओके थैंक यू एंड देन द नंबर 5 कोत्र शुड वी से कह प्लस अत्र और शुड वी और वी मस्ट से को प्लस अत्र। वस्तुतः कह इत्येव आदिम विभागः भवति अनन्तरं तत्र क्रिया भवति बहु क्रियात् बह्वीनां क्रियाणाम् अनन्तरं को इति लभ्यते अतः शक्यते कः प्लस अत्र इत्यपि शक्यते दोषः नास्ति। ओके धन्यवादः। अस्तु धन्यवादः। अग्रे अत्र भवतां किं संस्कृत वाक्यरचना कौशलं कथम् इति अत्र परिशीलनं भवति। इदानीम् अहं न पृच्छामि यद् मया दर्शितं तस्य पठनमेव भवति इति चिन्तयामि। वेङ्कटमहोदय। नमो नमः। नमो नमः। वाक्ये योजयत पञ्चानामेव नेत्राभ्याम् अहं नेत्राभ्यां प्रपञ्चं पश्यामि। नवनीतं कृष्णः नवनीतम् अचोरयत्। पुरतः देवालयस्य पुरतः नदी वहति। क्रीडितुं त्वं कन्दुकेन क्रीडितुम् इच्छसि अतः बालः बुभुक्षितः अतः रोदिति। मम नाम मार्ताण्डः अहं वैद्यः। सम्यक् धन्यवादः महोदय। धन्यवादः। अत्र मया तत्र परिच्छेदलेखनसन्दर्भे आदौ किं लट्लकारः उपयुज्यते चेत्
सर्वत्र लट्लकारः एव भवेत्, लङ्लकारः चेत् लङ्लकारः एव भवेत् इति उक्तवती। परन्तु अत्र वाक्ये योजयत इत्यत्र यं कमपि लकारम् उपयोगं कुर्वन्तु, परन्तु तत्र कर्ता कः भवति? अहमिति उत्तमपुरुषः, तर्हि क्रियापदमपि उत्तमपुरुषे एव भवेत्। कृष्णः प्रथमपुरुषः, अत्र अचोरयत् इति प्रथमपुरुष एकवचनं। देवालयस्य पुरतः नदी वहति, त्वम् इति भवति चेत् मध्यमपुरुषस्य। एवं अत्र कर्तृपदं पुनः क्रियापदे अवधानं भवेत्। अत्र मम नाम मार्ताण्डः, भवतां स्वस्य नाम अपि लेखितुं शक्नुवन्ति, अथवा यदि अन्यं वाक्यं लेखितुम् इच्छन्ति चेत् तर्हि एवमपि लेखितुं शक्नुवन्ति। तत् मम पुस्तकं, तत् मम पुस्तकं, सा मम लेखनी, सः मम स्यूतः। एवं किं जनरल सेंटेन्सेस वाक्यानि अपि भवितुं शक्नुवन्ति। अग्रे समयः प्रायः सर्वं समापयितुं न शक्नोमि इति चिन्तयामि, अतः तत्र प्रश्नपत्रं यद्यपि तत्र स्थापितम्, एतदनन्तरमेव पश्यामः।